गणेशाय नमः ॐ गणान्त्वा गणपतिं हवामहे प्रियाणान्त्वा प्रियपतिं हवामहे निधीनान्त्वा निधिपतिं हवामहे भवतो मम आहमजा निगर्भधमा त्वमजा गर्भ सत्र ऋन्म्ज्योतिरमृता अभूम दिविव्या अध्याम वेदा मेवान्स्व्योतिगणेशा नम ओं ब्रह्मणस्पत नम हरि ओम ॐ नमस्ते गणपतये त्वमेव प्रत्यक्षम् तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हरतासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वम् साक्षादात्मासि नित्यम् ऋतं वच्मि सत्यं वच्मि अवत्वम् माम् अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानूचानमवशिष्यम् अवपश्चात्तात् अवपुरत्तात् अवोत्तरात्तात् अवदक्षिणात्तात् <imanskrit> सर्वतो माम् पाहि पाहि समन्तात् त्वम् वाङ्मयस्त्वम् चिन्मयः त्वमानन्दमयस्त्वम् ब्रह्ममयः त्वम् सच्चिदानन्दाद्वितीयोऽसि त्वम् प्रत्यक्षम् ब्रह्मासि त्वम् ज्ञानमयो विज्ञानमयोऽसि सर्वम् जगदिदम् त्वत्तो जायते सर्वं जगदिदम् त्वत्सत्तिष्ठति सर्वम् जगदिदम् त्वयि दयमेष्यति सर्वं जगदिदम् त्वयि प्रत्येति त्वम् भूमिरापो नलो निलो नभः त्वं चत्वारि वाक्पदानि त्वम् गुणत्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वमवस्थात्रयातीतः त्वम् मूलाधारस्थितोऽसि नित्यम् त्वम् शक्तित्रयात्मकः त्वाम् योगिनोऽध्यायन्ति नित्यम् त्वम् ब्रह्मा त्वम् विष्णुस्त्वम् रुद्रस्त्वमिन्द्रस्त्वमग्निस्त्वम् वायुस्त्वम् सूर्यस्त्वम् चन्द्रमास्त्वम् ब्रह्मभूरुभुवस्त्वरो गणादीम् पूर्वमुच्चार्य वरणादींस्तदनन्तरम् अनुस्वारः परतरः अरधेन्दुलसितम् तारेण रुद्धम् एतत्तवमनुस्वरूपम् गकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्चान्त्यरूपम् बिन्दुरुत्तररूपम् नातः सन्धानम् संहिता सन्धिः सैषा गणेशविद्या गणकरुषिः निचद्गायत्री छन्दः गणपतिर्देवता ओम् गङ्गणपतये नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नोदन्ती प्रचोदयात् एकदन्तं चतुर्हस्तं पाशमं रदम् च वरदं हस्तैर्विभ्राणम् मूषकध्वजम् रक्तं लम्बूतनं सूरुपाकरणकम् रक्तवाससम् रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितम् भक्तानुकंपिनं देवं जगत्कारणमच्युतम् आविर्भूतम् च सृष्ट्यादौ प्रकृतेः पुरुषात् परम् एवम् ध्यायति यो नित्यम् स योगी योगिनाम् वरः नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्ते स्तुलम्बोदरायैकदन्ताय विघ्ननाशिनी शिवसुताय श्रीवरदमूर्तये नमः ओम् एतदसर्वशीर्षंयोधीते स ब्रह्मभूयाय कल्पते स सर्वविघ्नैर्न बाध्यते स सर्वतः सुखमेधते स पञ्चमहापात् प्रमुच्यते सायमधीयानो दिवसकृतम् पापन्नाशयति प्रातरधीयानो रात्रिकृतम् पापन्नाशयति सायम् प्रातः प्रयुञ्जानो पापो भवति सर्वत्राधीयानोपविघ्नो भवति धर्मार्थकाममोक्षम् च विन्दति इदमथर्वशीर्षमशिष्यायन देयम् यो यदे मोहात् दास्यति स पापीयान् भवति सहस्रावर्तनाद्यम् काममधीते तन्तमनेन साधयेत् अनेन गणपतिमभिषिङ्क्षते स वाग्मी भवति चतुर्थ्या मनश्नम् जपति स भवति इत्यथर्वणवाक्यम् ब्रह्मात्यावरणम् विद्यान्न बिभेति कदाचनेति यो दूर्वाङ्कुरैर्यजति स वै श्रवणोपमो भवति यो लाजैर्यजति स यशोवान् भवति स भवति यो मोदकसहस्रेण यजति स वाञ्छितफलमवाप्नोति यः साजः समिद्भिर्यजति स सर्वम् लभते स सर्वम् लभते अष्टौ ब्राह्मणान् सम्यग्राहयित्वा सूर्यवर्चस्वी भवति सूर्यग्रहे महानद्याम् प्रतिमा सन्निधौ वा जप्त्वा सिद्धमन्त्रो भवति महाविघ्नात् प्रमुच्यते महातोषात् प्रमुच्यते महापापात् प्रमुच्यते स सर्वविद्भवति स सर्वविद्भवति य एवम् वेद इत्युपनिषत् ॐ सह ना भवतु सह नौ भुनक्तु सह तेजस्विनावधीतमस्तु मा विद्विषा वहै ॐ शान्तिः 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 मङ्गलमूर्ती मोर्या गणपति मोर्या श्री श्रीसद्गुरु सती गोदावरी उपासनी बाबा महाराज की जय